श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये धर्मसारनिरूपणं नाम एकोनत्रिंशोऽध्यायः। यदैव कृष्णौ सकलाधिराज्ये युधिष्ठिरं यौवराज्ये च भीमं विप्रैर्युतावभिषिच्याशिषश्च युक्ता दत्त्वा हर्षयामास तुस्तौ। तदैव चार्वाक इति प्रसिद्धं रक्षस्त्रिदण्डी यतिरेव भूत्वा युधिष्ठिरं गर्हयामास विप्रास्त्वाङ्गर्हयन्तीति सुपापशीलः। भस्मीभवाश्वेव ततस्त्वितीरिते क्षणादभूत् पापतमः स भस्मसात्। भस्मीकृतेऽस्मिन् यतिवेषधारिणि युधिष्ठिरं दुःखितं वृष्णिसिंहः। प्रोवाच नायं यतिरुग्रकर्मा सुयोधनस्यैव सखा सुपापः। रक्षोधमो यन्निहतोऽद्य विप्रैस्तन्मा शुचः कृतकार्योऽद्य राजन्। तीरितः शान्तमनः स विप्रान् सन्तर्पयामास धनैश्च भक्त्या। असान्त्वयच्च बान्धवान् स पौरसंश्रयादिकान्। ददौ यथेष्टतो धनं ररक्ष चानुपूर्ववत्। स भीष्मद्रोणकर्णानां वधाद्दुर्योधनस्य च पापाशङ्कीतप्यमानो राज्यत्यागे मनोदधे। सोऽनुजैः कृष्णया विप्रैरप्युक्तो धर्मशासनम्। भीमं सम्प्रार्थयित्वैव न वेत्सीत्याह फल्गुनम्। तस्मिन् क्रुद्धे नृपं प्राहुर्विप्रास्त्वत्तोऽपि धर्मवित्। शक्रोऽर्जुन इति श्रुत्वाप्येतद्धर्मे ससंशयम्। मत्स्नेहादेव सर्वेऽपि धर्मोऽयमिति वादिनः। इत्येवं शङ्कमानन्तमूचतुर्विप्रयादवौ। कृष्णौ धर्मोऽयमित्येव शास्त्रयुक्त्या पुनः पुनः। नातिनिश्चितबुद्धिं तदापि पुरुषोत्तमौ। हतपक्षगतत्वेन त्वच्छङ्काया अगोचरः। यतो भीष्मस्ततो याहितमित्यूचतुरव्ययौ। सताभ्यां भ्रातृभिश्चैव मुनिभिश्च समन्वितः। भीष्मं ययौ लज्जितेऽस्मिंस्तं भीष्मायाह केशवः। पृच्छेत्युक्तः स भीष्मेण पप्रच्छाखिलमञ्जसा। अत्रोवाचाखिलान् धर्मान् कृष्णो भीष्मशरीरगः। भीष्मो ह्याह हरिं पार्था बोधनीयास्त्वयैव हि। का शक्तिर्मम देवेश पार्थान् बोधयितुं प्रभो। इत्युक्तो भगवानाह त्वत्कीर्त्यै त्वयि संस्थितः। प्रवक्ष्याम्यखिलान् धर्मान् सूक्ष्मं तत्त्वमपीतिह। राज्ञः प्रथमतो धर्मो भगवद्धर्मपालनम्। तदर्थं कण्टकोद्धारो धर्मा भागवता अपि। मनोवाक्कर्मभिर्विष्णोरच्छिद्रत्वेन चार्चनम्। पूर्णाशेषगुणो विष्णुः स्वतन्त्रश्चैक एव तु। तद्वशं सर्वमन्यच्च सर्वदेति विनिश्चयः। देवताक्रमविज्ञानमपूजान्यस्य वै हरेः। पूजा भागवतत्वेन देवादीनां च सर्वशः। वृथा कर्मा कृतिः क्वापि निराशीस्त्वं सदैव च। विष्णोर्भागवतानां च प्रतीपस्याकृतिः सदा। परस्परविरोधे तु विशिष्टस्यानुकूलता। प्रियं विष्णोस्तदीयानामपि सर्वं समाचरेत्। धर्ममप्यप्रियं तेषान्नैव किञ्चित् समाचरेत्। साम्ये विरोधे च बहूननुवर्तेत वैष्णवान्। एते साधारणा धर्मा ज्ञेया भागवता इति। तत्त्वविज्ञापनं धर्मो विप्रस्य तु विशेषतः। शारीरदण्डसन्त्यागः पुत्रभार्यादिकानृते। तत्रापि नाङ्गहानिः स्याद्वेदना वा चिरन्न तु। न चार्थदण्डः कर्तव्यो विप्रवैश्यादिभिः क्वचित्।
शारीरदण्डविषये वैश्यादीनाञ्च विप्रवत् यथा लब्धेन वर्तेत भिक्षया वा द्विजोत्तमः शिष्ययाज्योपलब्धैर्वा क्षत्रधर्मेण वा पदी महापदिविषान् धर्मैः क्षत्रियः सुरविप्रयोः अन्यत्र सर्ववित्तेन वर्तेतैतांश्च पालयन् विरोधिनः क्षत्रियाच्च प्रसह्यैव हरेद्धनम् सामादिक्रमतो धर्मान् वर्तयेद्दण्डतोऽन्ततः अपलायी सदा युद्धे सतां कार्यमृते क्वचित् कृषिवाणिज्यगोरक्षाकुसीदं वैश्यजीवनम् परिचर्यैव शूद्रस्य वृत्तिरन्ये स्वपूर्ववत् वर्तेयुर्ब्राह्मणाद्याश्च क्रमात् पूज्या हरिप्रियाः हरिभक्तावनुच्चस्तु वर्णोच्चो नातिपूज्यते विना प्रणामं पूज्यस्तु वर्णहीनो हरिप्रियः आदरस्तत्र कर्तव्यो यत्र भक्तिर्हरेर्वरा ज्ञापनं क्षत्रियाणां च धर्मो विप्राभ्यनुज्ञया तदभावे तु वैश्यानां शूद्रस्य परमापदी वर्णेष्वज्ञेष्ववर्णस्तु न ज्ञानी स्यात् कथञ्चन इति श्रुतेरवर्णस्य ज्ञापनप्राप्तिरेव न ज्ञेयं सर्वं त्रिवर्णस्थस्त्रीभिर्वेदान् विनाखिलम् स्वीयपुन्नियतिस्त्रीणां स्वदारनियतिर्नृणाम् धर्मो गुणोत्तमानां तु स्मृत्यैवान्धन्तमो व्रजेत् गुणसर्वस्वहानिः स्यादुत्तरोत्तरतोऽत्र च अधोऽधिकदोषः स्यात् स्त्रीणामन्यत्र मध्यतः वेदा अप्युत्तमस्त्रीभिः कृष्णाद्याभिरिवाखिलाः देव्यो मुनिस्त्रियश्चैव नरादिकुलजा अपि उत्तमा इति विज्ञेया सच्छूद्रैरप्यवैदिकम् ज्ञेयमन्यैर्हरेर्नाम निजकर्तव्यमेव च सर्वथान्धन्तमो याति वरं सदृशमेव च यो विष्णोर्मन्यते किञ्चित् गुणैः कैश्चिदपि क्वचित् ब्रह्मेशानादिकमपि भेदं यो वा न मन्यते भेददृक् तद्गुणादौ वा प्रादुर्भावगतेऽपि यः प्राकृतं देहमथवा दुःखाज्ञानश्रमादिकम् मन्यते तारतम्यं वा तद्भक्तेष्वन्यथैव यः मनोवाक्तनुभिर्यो वा तस्मिंस्तद्भक्त एव वा विरोधकृद्विष्णवधीनादन्यत्किञ्चिदपि स्मरन् अन्याधीनत्वविच्चास्य सर्वपूर्त्यविदेव च भक्तिहीनाश्च ते सर्वे तमोऽन्धं यान्त्यसंशयम् तत्त्वे संशययुक्ता ये सर्वे ते निरयोपगाः दोषेभ्यस्ते गुणाधिक्येनैव यान्त्यधमां गतिम् गुणदोषसाम्ये मानुष्यं सर्वदैव पुनः पुनः यावद्दोषक्षयश्चोर्ध्वा गतिः क्रमश एव तु सर्वदोषक्षये मुक्तिरात्मयोग्यानुसारतः भक्तिज्ञानोन्नतावेव स्वर्गश्च शुभकर्मणः विष्णुवैष्णववाक्येन हानिः पापस्य कर्मणः इत्यादिधर्मसर्वस्वं भीष्मस्थेनैव विष्णुना पार्थानां गदितं तच्च श्रुत्वा धर्मसुतोऽनुजान् पप्रच्छ विदुरञ्चैव सारं धर्मादिषु त्रिषु आह क्षत्ताद्धर्ममेव सारमर्थं च मध्यमम् नीचं कामन्निष्फलत्वादर्थमेवार्जुनोऽब्रवीत् सारं सद्विविधो ज्ञेयो दैवो मानुष एव च दैवो विद्या हिरण्यादिर्मानुषः परिकीर्तितः मध्यमो धर्म एवात्र साध्यं साधनमेव च विद्याह्वयोऽर्थो धर्मस्य विद्ययैव विमुच्यते मानुषोऽर्थोऽपि विद्यायाः कारणं सुप्रयोजितः तुष्टोऽर्थेन गुरुर्यस्मात् कैवल्यं दातुमप्यलम् धर्मार्थतां विनाप्यर्थैस्तुष्येयुर्गुरुदेवताः
यमावत्रविदां श्रेष्ठावर्जुनोक्तमनूचतुः अथाह भीमः प्रवरः सुतत्वदृशां समस्तानभिभाष्य हर्षात् स्मयन्न कामादतिरिक्तमस्ति किञ्चिच्छुभं क्वावरतां स यायात् काम्यं हि कामाभिधमाहुरार्याः काम्याः पुमर्थाः सहसा धनैर्यत् अकाम्यतां यात्य पुमर्थ एव पुमर्थितत्वाद्धिपुमर्थ उक्तः विज्ञानभक्त्यादिकमप्यतीव तत्साधनं कामबहिष्कृतं चेत् न साधनं स्यात् परमोऽपि मोक्षो न साध्यतां याति विना हि कामात् परात्परोऽप्यादिपुमान् हरिश्च स्वस्येतरेषामपि काम्य एव अकामितो वाग्गतिमेव दद्यात् कामः पुमर्थोऽखिल एव तेन छैव कामोऽस्तु तथापि नैतामृते हि चित्वं घटकुड्यवत् स्यात् सारस्ततस्सैव चिदात्मिकापि सा चेतना गूढतनुः सदैव न प्रश्नयोग्यः पृथगेव कामस्तेनैष राजन् यदि तारतम्यम् इच्छस्य यन्ते त्रिविधो हि वेद्यो धर्मार्थयुक्तः परमो मतोऽत्र एका विरोधी यदि मध्यमोऽसौ द्वयोर्विरोधी तु स एव नीचः तस्मात् स्वबुद्धिप्रमदाभिरेव कामं रमेथा अनुरूपकामः राजन्न कामादपरं शुभं हि परो हि कामो हरिरेव येन प्राज्ञः सुहृच्चन्दनसारलिप्तो विचित्रमाल्याभरणैरुपेतः इदं वचो व्याससमासयुक्तं सम्प्रोच्य भीमो विररामवीरः प्रशस्य भीममन्यांश्च राजा मोक्षमथास्तुवत् स्वयुक्तेरप्रतीपत्वान्निराचक्रे न मारुतिः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये धर्मसारनिरूपणं नाम 39 श्रीमद्वेषार्पणमस्तु।